श्री दुर्गायै नमः। श्री दुर्गा सप्तशते द्वितीयोऽध्यायः विनियोगः। ॐ मध्यमचरित्रस्य विष्णुर्ऋषेः महालक्ष्मीर्देवता उष्णिक् छन्दः शाकम्भरे शक्तिः दुर्गा बीजं वायोस्तत्त्वं यजुर्वेदः स्वरूपं श्री महालक्ष्मी प्रीत्यर्थं मध्यमचरित्रजपे विनियोगः। ॐ मध्यमचरित्रस्य विष्णुर्ऋषेः महालक्ष्मीर्देवता उष्णिक् छन्दः शाकम्भरे शक्तिः दुर्गा बीजं वायोस्तत्त्वं यजुर्वेदः स्वरूपं श्री महालक्ष्मी प्रीत्यर्थं मध्यमचरित्रजपे विनियोगः। अथ ध्यानम्। ॐ अक्षस्रक्परशुं गदेशुकुलिशं पद्मं धनुष्कर्णिकां दण्डं शक्तिमसिं च चर्मजलजं घण्टां सुराभाजनं शूलं पाशसुदर्शने च ददते हस्तैः प्रसन्नाननां शिवे सैरभमर्दिनीमिह महालक्ष्मीं सरोजस्थिताम्। ॐ अक्षस्रक्परशुं गदेशुकुलिशं पद्मं धनुष्कर्णिकां दण्डं शक्तिमचिं च चर्मजलजं घण्टं सुराभाजनं शूलं पाशसुदर्शने च ददतिं हस्ते प्रसन्नाननां शिवे शैरभमर्दिनीमिह महालक्ष्मीं सरोजस्थिताम्। ॐ ह्रीं ऋषिरुवाच देवासुरमभोद्युद्धं पूर्णमब्दशतं पुरा महिष्यसुराणामधिपे देवानां च पुरन्दरे देवासुरमभोद्युद्धं पूर्णमब्दशतं पुरा महिष्यसुराणामधिपे देवानां च पुरन्दरे तत्रासुरैर्महावीर्यैर्देवसैन्यं पराजितं जित्वा च सकलान् देवा निन्द्रोऽभून्महिषासुरः। तत्रासुरैर्महावीर्यैर्देवसैन्यं पराजितं जित्वा च सकलान् देवा निन्द्रोऽभून्महिषासुरः। ततः पराजिता देवाः पद्मयोनिं प्रजापतिं पुरस्कृत्य गतास्तत्र यत्रेष गरुडध्वजौ। ततः पराजिता देवाः पद्मयोनिं प्रजापतिं पुरस्कृत्य गतास्तत्र यत्रेष गरुडध्वजौ। यथा वृत्तं तयोस्तद्वन् महिषासुरचेष्टितं त्रिदशः कथयामासुर्देवाभिभवविस्तरं। यथा वृत्तं तयोस्तद्वन् महिषासुरचेष्टितं त्रिदशः कथयामासुर्देवाभिभवविस्तरम्। सूर्येन्द्राण्यनिलेन्दूनां यमस्य वरुणस्य च अन्येषां चाधिकारां च स्वयमेवादितिष्ठते। सूर्येन्द्राण्यनिलेन्दूनां यमस्य वरुणस्य च अन्येषां चाधिकारां च
स्वयमेवादितिष्ठते स्वर्गान्निराकृताः सर्वे तेन देवागणा भुवि विचरन्ते यथा मर्त्या महिषेण दुरात्मना स्वर्गान्निराकृताः सर्वे तेन देवागणा भुवि विचरन्ते यथा मर्त्या महिषेण दुरात्मना एतद्वः कथितं सर्व मम रारे विचेष्टितं शरणं वा प्रपन्नास्मो वदस्तस्य विचिन्त्यताम् एतद्वः कथितं सर्व मम रारे विचेष्टितं शरणं वा प्रपन्नास्मो वदस्तस्य विचिन्त्यताम् इत्थं निशम्य देवानां वचांसि मधुसूदनः चकार कोपं शम्भुश्च भ्रुकुटिकुटिलाननौ इत्थं निशम्य देवानां वचांसि मधुसूदनः चकार कोपं शम्भुश्च भ्रुकुटिकुटिलाननौ ततो ते कोपपूर्णस्य चक्रिणो वदनात्ततः निश्चक्रामा महत्तेजो ब्रह्मणः शङ्करस्य च ततो ते कोपपूर्णस्य चक्रिणो वदनात्ततः निश्चक्रामा महत्तेजो ब्रह्मणः शङ्करस्य च अन्येषां चैव देवानां शक्रादीनां शरीरतः निर्गतं सुमहत्तेजस्तच्चक्यं समगच्छत अन्येषां चैव देवानां शक्रादीनां शरीरतः निर्गतं सुमहत्तेजस्तच्चक्यं समगच्छत अतीव तेजसः कूटं ज्वलन्तामिव पर्वतं ददृशुस्ते सुरास्तत्र ज्वालाव्याप्तदिगन्तरम् अतीव तेजसः कूटं ज्वलन्तामिव पर्वतं ददृशुस्ते सुरास्तत्र ज्वालाव्याप्तदिगन्तरम् अतुलं तत्र तत्तेजः सर्वदेवा शरीरजम् एकस्थं तदभून्नारे व्याप्तलोकत्रयं त्विषा अतुलं तत्र तत्तेजः सर्वदेवा शरीरजम् एकस्थं तदभून्नारे व्याप्तलोकत्रयं त्विषा यद् भूच्छम्भवं तेजस्तेना जायत तन्मुखं यं येन चाभवन् केशा बाहवो विष्णु तेजसा यद् भूच्छम्भवं तेजस्तेना जायत तन्मुखं यं येन चाभवन् केशा बाहवो विष्णु तेजसा सौम्येन स्तनयोर्युग्मं मद्यं चन्द्रेण चाभवत् वारुणेन च झङ्गूरो नितम्बस्तेजसा भुवः सौम्येन स्तनयोर्युग्मं मद्यं चन्द्रेण चाभवत् वारुणेन च झङ्गूरो नितम्बस्तेजसा भुवः ब्रह्मणस्तेजसा पादौ तदङ्गुल्योर्कतेजसा वचोनां च कराङ्गुल्यः कौबेरेण च नासिका ब्रह्मणस्तेजसा पादौ तदङ्गुल्योर्कतेजसा वचोनां च कराङ्गुल्यः कौबेरेण च नासिका तस्यास्तु दन्तः सम्भूतः प्राजापत्येन तेजसा नयनत्रेतयं यज्ञे तथा पावकतेजसा
तस्यातो दन्तः सम्भूतः प्राजापत्येन तेजसा नयनत्रेतयं यज्ञे तथा पावक तेजसा ब्रुवौच सन्ध्ययोस्तेजः श्रवणावनिलस्य च अन्येषा चैव देवानां संभवस्तेजसां शिवा ब्रुवौच सन्ध्ययोस्तेजः श्रवणावनिलस्य च अन्येषा चैव देवानां संभवस्तेजसां शिवा ततः समस्तदेवानां तेजो राशे समुद्भवाम् तां विलोक्य मोदं प्रापो रम रामहिषार्दितः ततः समस्तदेवानां तेजो राशे समुद्भवाम् तां विलोक्य मोदं प्रापो रम रामहिषार्दितः शूलं शूलाद्विनिष्कृष्य ददौ तस्यै पिनाकधृक् चक्रं च दत्तवान् कृष्णः समुत्पाद्य स्वचक्रतः शूलं शूलाद्विनिष्कृष्य ददौ तस्यै पिनाकधृक् चक्रं च दत्तवान् कृष्णः समुत्पाद्य स्वचक्रतः शङ्खं च वरुणः शक्तिं ददौ तस्यै हुताशनः मारुतो दत्तवांश्चापं बाणपूर्णे तथेषुदे शङ्खं च वरुणः शक्तिं ददौ तस्यै हुताशनः मारुतो दत्तवांश्चापं बाणपूर्णे तथेषुदे वज्रमिन्द्रः समुत्पाद्य कुलिशादमराधिपः ददौ तस्यै सहस्राक्षो घण्टामैरावताद्गजात् वज्रमिन्द्रः समुत्पाद्य कुलिशादमराधिपः ददौ तस्यै सहस्राक्षो घण्टामैरावताद्गजात् कालदण्डाद्यमोदण्डं पाशं चम्बोपतिर्ददौ प्रजापतिश्चाक्षमालां ददौ ब्रह्मा कमण्डलोम् कालदण्डाद्यमोदण्डं पाशं चम्बोपतिर्ददौ प्रजापतिश्चाक्षमालां ददौ ब्रह्मा कमण्डलोम् समस्तरोमकूपेषु निजरश्मिन् दिवाकरः कालश्च दत्तवान् खड्गं तस्याश्चर्म च निर्मलम् समस्तरोमकूपेषु निजरश्मिन् दिवाकरः कालश्च दत्तवान् खड्गं तस्याश्चर्म च निर्मलम् क्षीरोदश्चामलं हार मजरे च तथाम्बरे चूडामणिं तथा दिव्यं कुण्डले कटकानि च क्षीरोदश्चामलं हार मजरे च तथाम्बरे चूडामणिं तथा दिव्यं कुण्डले कटकानि च अर्धचन्द्रं तथा शुभ्रं केयूरान् सर्वबाहुषु नूपुरौ विमलौ तद्वत् ग्रैवेयकमनुत्तमम् अर्धचन्द्रं तथा शुभ्रं केयूरान् सर्वबाहुषु नूपुरौ विमलौ तद्वत् ग्रैवेयकमनुत्तमम् अङ्गुलीयकरत्नानि समस्तास्वङ्गुलेषु च विश्वकर्मा ददौ तस्यै परशुं चाति निर्मलम् अङ्गुलीयकरत्नानि समस्तास्वङ्गुलेषु च विश्वकर्मा ददौ तस्यै परशुं चाति निर्मलम् अस्त्राण्यनेकरूपाणि तथा भेद्यं च दंशनम्
अम्लान पंकजां मालां शिरत्सुरसि चापराम् अस्त्राण्यनेकरूपाणि तथा भेद्यं च दंशनम् अम्लान पंकजां मालां शिरत्सुरसि चापराम् अददज्जलदिस्तस्य पंकजं चातिशोभनम् हिमवन्वाहनं सिंहं रत्नानि विविधानि च अददज्जलदिस्तस्य पंकजं चातिशोभनम् हिमवन्वाहनं सिंहं रत्नानि विविधानि च ददावशून्यं सुरया पानपात्रं धनाधिपः शेषश्च सर्वनागेषु महामणि विभूषितं ददावशून्यं सुरया पानपात्रं धनाधिपः शेषश्च सर्वनागेषु महामणि विभूषितं नागहारं ददौ तस्यै दत्ते यः पृथिवीमिमाम् अन्यैरपि सुरैर्देवे भूषणैरायुधैस्तथा नागहारं ददौ तस्यै दत्ते यः पृथिवीमिमाम् अन्यैरपि सुरैर्देवे भूषणैरायुधैस्तथा सम्मानिता ननादोच्चे सट्टहासं मुहुर्मुहुः तस्यानादेन घोरेण कृत्स्नमापूरितं नभः सम्मानिता ननादोच्चे सट्टहासं मुहुर्मुहुः तस्यानादेन घोरेण कृत्स्नमापूरितं नभः अमायता ते महता प्रतिशब्दो महानभूत् चुक्षुवो सकलालोका समुद्राश्च च कम्पिरे अमायता ते महता प्रतिशब्दो महानभूत् चुक्षुवो सकलालोका समुद्राश्च च कम्पिरे चचाल वसुधा चेलो सकलाश्च महीधरा जयेते देवाश्च मुदा तामोचो सिंहवाहिने चचाल वसुधा चेलो सकलाश्च महीधरा जयेते देवाश्च मुदा तामोचो सिंहवाहिने तुष्टो वुर्मुनयश्चैनां भक्ति नम्रात्ममूर्तयः दृष्ट्वा समस्तं संक्षुब्धं त्रैलोक्यममरारयः तुष्टो वुर्मुनयश्चैनां भक्ति नम्रात्ममूर्तयः दृष्ट्वा समस्तं संक्षुब्धं त्रैलोक्यममरारयः सन्नद्धाखिलसैन्यास्ते समुत्थस्थो हृदायुधः आह किमेतदिति क्रोधादाभाष्य महिषासुरः सन्नद्धाखिलसैन्यास्ते समुत्थस्थो हृदायुधः आह किमेतदिति क्रोधादाभाष्य महिषासुरः अभ्यधावत तं शब्द मशेषैरासुरैर्वृतः स ददर्श ततो देवीं व्याप्तलोकत्रयां तेषाम् अभ्यधावत तं शब्द मशेषैरासुरैर्वृतः स ददर्श ततो देवीं व्याप्तलोकत्रयां तेषाम् पादाक्रन्त्या नतभुवम् किरीटोल्लिखिताम्बरां क्षोभिता शेषपातालां धनुर्जाने स्वनेन तां पादाक्रन्त्या नतभुवं किरीटोल्लिखिताम्बरां क्षोभिता शेषपातालां धनुर्जाने स्वनेन तां दिशो भुजत्सहस्रेण समन्ताद्व्याप्य संस्थिताम् ततः प्रवावृते युद्धं तया देव्यासुरद्विषां
दिशो भुज सहसरेण समन्ताद्व्याप्य संस्थिताम् ततः प्रवावृते युद्धम् तया देव्यासुरद्विषाम् शस्त्रास्त्रैर्बहुधा मुक्तैरादेपितदिगन्तरम् महिषासुरसेनानिश्चिक्षुराख्यो महासुरः शस्त्रास्त्रैर्बहुधा मुक्तैरादेपितदिगन्तरम् महिषासुरसेनानिश्चिक्षुराख्यो महासुरः युयुदे चामरश्चान्यैश्चतुरङ्गबलान्वितः रथानामयुतः षड्बे रुद्रग्राख्यो महासुरः युयुदे चामरश्चान्यैश्चतुरङ्गबलान्वितः रथानामयुतः षड्बे रुद्रग्राख्यो महासुरः अयुध्यतायुतानां च सहस्रेण महाहनो पञ्चाशद्भिश्च नियुते रचिलो मा महासुरः अयुध्यतायुतानां च सहस्रेण महाहनो पञ्चाशद्भिश्च नियुते रचिलो मा महासुरः अयुतानां शतैः षड्भिर्बास्कलो युयुधे रणे गजवाजे सहस्रौघैरनेकैः परिवारितः अयुतानां शतैः षड्भिर्बास्कलो युयुधे रणे गजवाजे सहस्रौघैरनेकैः परिवारितः वृतो रथानां कोट्या च युद्धे तस्मिन्न युध्यत बिडालाख्ययुतानां च पञ्चाशद्भिरथायुतये वृतो रथानां कोट्या च युद्धे तस्मिन्न युध्यत बिडालाख्ययुतानां च पञ्चाशद्भिरथायुतये युयुधे संयुगे तत्र रथानां परिवारितः अन्ये च तत्रायुतशो रथनागहयैर्वृताः युयुधे संयुगे तत्र रथानां परिवारितः अन्ये च तत्रायुतशो रथनागहयैर्वृताः युयुधो संयुगे देव्या स तत्र महासुरः कोटिकोटि सहस्रस्तो रथानां दन्तिनां तथा युयुधो संयुगे देव्या सह तत्र महासुरः कोटिकोटि सहस्रस्तो रथानां दन्तिनां तथा हयानां च वृतो युद्धे तत्र भून्महिषासुरः तोमरैर्बिन्दिपालश्च शक्तिभिर्मुचलस्तथा हयानां च वृतो युद्धे तत्र भून्महिषासुरः तोमरैर्बिन्दिपालश्च शक्तिभिर्मुचलस्तथा युयुधो संयुगे देव्या खड्गैः परशुपट्टिशैः केचिच्च चक्षिपुः शक्ते केचित् पाशांस्तथा परे युयुधो संयुगे देव्या खड्गैः परशुपट्टिशैः केचिच्च चक्षिपुः शक्ते केचित् पाशांस्तथा परे देवीं खड्गप्रहारेस्तु ते तं हन्तुं प्रचक्रमो सापे देवे ततस्ताने शस्त्राण्यस्त्राणि चण्डिका देवीं खड्गप्रहारेस्तु ते तं हन्तुं प्रचक्रमो सापे देवे ततस्ताने शस्त्राण्यस्त्राणि चण्डिका लीलयैव प्रचेच्छेद निजशस्त्रास्त्रवर्षिणे अनायस्तानना देवे स्तूयमानाशुरर्षिवे लीलयैव प्रचेच्छेद निजशस्त्रास्त्रवर्षिणे
अनायस्तानना देवे स्तूयमानासुरार्षिभे मुमोचासुरदेहेषु शस्त्राण्यस्त्राणि चेश्वरे सोपे क्रुद्धो धूतचटो दिव्यावाहनकेसरे मुमोचासुरदेहेषु शस्त्राण्यस्त्राणि चेश्वरे सोपे क्रुद्धो धूतचटो दिव्यावाहनकेसरे चचारासुरसैन्येषु वनेष्विवाहुताशनः निःश्वासान्मुमुचेयाश्च युध्यमाना रणेऽम्बिका चचारासुरसैन्येषु वनेष्विवाहुताशनः निःश्वासान्मुमुचेयाश्च युध्यमाना रणेऽम्बिका ता एव सद्यः सम्भूता गणः शता च हस्रशः यो यो दुस्ते परशुभिर्बिन्दिपालासि पट्टिशै ता एव सद्यः सम्भूता गणः शता च हस्रशः यो यो दुस्ते परशुभिर्बिन्दिपालासि पट्टिशै नाशयन्तो असुरगणान् देवे शक्त्युपबृंहितः अवादयन्ता पटहान् गणः शङ्खास्तथा परे नाशयन्तो असुरगणान् देवे शक्त्युपबृंहितः अवादयन्ता पटहान् गणः शङ्खास्तथा परे मृदङ्गाश्च तथैवान्ये तस्मिन् युद्धामहोत्सवे ततो देवे त्रिशूलेन गदया शक्तिवृष्टिभिः मृदङ्गाश्च तथैवान्ये तस्मिन् युद्धामहोत्सवे ततो देवे त्रिशूलेन गदया शक्तिवृष्टिभिः खड्गादिभिश्च शतशो निजघानमहासुरां पातयामास चैवान्यान् घण्टास्वनविमोहितान् खड्गादिभिश्च शतशो निजघानमहासुरां पातयामास चैवान्यान् घण्टास्वनविमोहितान् असुरान् भुवि पाशेन बद्ध्वाचन्यन्न कर्षयत् केचिद्विदाकृतास्तीक्ष्णै खड्गपातैस्तथा परे असुरान् भुवि पाशेन बद्ध्वाचन्यन्न कर्षयत् केचिद्विदाकृतास्तीक्ष्णै खड्गपातैस्तथा परे विपोतिता निपातेन गदया भुवि शेरते वेमुश्च केचिद्रुदिरं मुचलेन वृषं हतः विपोथिता निपातेन गदया भुवि शेरते वेमुश्च केचिद्रुदिरं मुचलेन वृषं हतः केचिन्निपतिता भूमौ भिन्ना शूलेन वक्षसे निरन्तरः शरौघेण कृतः केचिद् रणाजिरे केचिन्निपतिता भूमौ भिन्ना शूलेन वक्षसे निरन्तरः शरौघेण कृतः केचिद् रणाजिरे श्येनानुकारिणः प्राणान् मुमुचुस्त्रे दशार्दनः केषाञ्चिद्बाहवश्छिन्नाश्छिन्नग्रीवास्तथा परे श्येनानुकारिणः प्राणान् मुमुचुस्त्रे दशार्दनः केषाञ्चिद्बाहवश्छिन्नाश्छिन्नग्रीवास्तथा परे शिरांसेपेतुरन्येषां मन्ये मध्ये विदारितः विच्छिन्ना जङ्घास्त्वपरे पेतुरुर्व्यामहासुरा शिरांसेपेतुरन्येषां मन्ये मध्ये विदारितः विच्छिन्ना जङ्घास्त्वपरे पेतुरुर्व्यामहासुरा एकापवक्षे चरणः
केचित् दिव्या द्विधा कृताः छिन्नेऽपि चान्ये शिरसे पतिताः पुनरुत्थिताः एका बह्वक्षे चरणाः केचित् दिव्या द्विधा कृताः छिन्नेऽपि चान्ये शिरसे पतिताः पुनरुत्थिताः कबन्धा युयुदुर्देव्या गृहीता परमायुधा नन्द्रितुश्चा परे तत्र युद्धे तुर्यलयाशिता कबन्धा युयुदुर्देव्या गृहीता परमायुधा नन्द्रितुश्चा परे तत्र युद्धे तुर्यलयाशिता कबन्धाश्चिन्ना शिरस खड्गशक्तिस्ते पाणयः तिष्ठ तिष्ठेति भाषन्तो देवे मन्ये महासुराः कबन्धाश्चिन्ना शिरसः खड्गशक्तिस्ते पाणयः तिष्ठ तिष्ठेति भाषन्तो देवे मन्ये महासुराः पातितैरथनागाश्वैरचुरैश्च वसुन्धरा अगम्या च भवत्तत्र यत्र भूत्स महारणः पातितैरथनागाश्वैरचुरैश्च वसुन्धरा अगम्या च भवत्तत्र यत्र भूत्स महारणः शोणितौ घा महानद्यः सद्यस्तत्र प्रशुश्रुवुः मध्ये चासुरसैन्यस्य वारणासुरवाजिनां शोणितौ घा महानद्यः सद्यस्तत्र प्रशुश्रुवुः मध्ये चासुरसैन्यस्य वारणासुरवाजिनां क्षणेन तन्महासैन्यमसुराणां तथाम्बिका निन्यैक्षयं यतावन्निस्तृणदारो महाचयं क्षणेन तन्महासैन्यमसुराणां तथाम्बिका निन्यैक्षयं यतावन्निस्तृणदारो महाचयम् स च सिंहो महानाद मुत्सृज्जन्दुतकेशरः शरीरेभ्यमरारेण मचो निव विचिन्वते स च सिंहो महानाद मुत्सृज्जन्दुतकेशरः शरीरेभ्यमरारेण मचो निव विचिन्वते दिव्या गणेश्च तैस्तत्र कृतं युद्धं महासुरैः यथैषं तुतुषुर्देवः पुष्पवृष्टिमुचो देवे ॐ दिव्या गणेश्च तैस्तत्र कृतं युद्धं महासुरैः यथैषं तुतुषुर्देवः पुष्पवृष्टिमुचो देवे ॐ इति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवे महात्म्ये महिषासुरसैन्यवधो नाम द्वितीयोऽध्यायः इति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवे महात्म्ये महिषासुरसैन्यवधो नाम द्वितीयोऽध्यायः।